भजे विशेषसुन्दरं समस्तपापखण्डनं स्वभक्तचित्तरञ्जनं सदैव राममद्वयं सदैव राममद्वयं सदैव राममद्वयं जटाकलापशोभितं समस्तपापनाशकं स्वभक्तभीतिभञ्जनं भजे राममद्वयं भजे राममद्वयं भजे राममद्वयं निजस्वरूपबोधकं कृपाकरं भवापहं समं शिवं निरञ्जनं भजे राममद्वयं भजे राममद्वयं भजे राममद्वयं सह प्रपञ्चकल्पितं ह्यनात्मरूपवास्तवं निराकृतिं निरामयं भजे राममद्वयं भजे राममद्वयं भजे राममद्वयं निष्प्रपञ्चनिर्विकल्पनिर्मलं निरामयं चिदेकरूपसन्ततं भजे राममद्वयं भजे राममद्वयं भजे राममद्वयं भवाधिपोतरूपकं ह्यशेषदेहकल्पितं गुणाकरं कृपाकरं भजे राममद्वयं भजे राममद्वयं भजे राममद्वयं महासुवाक्यबोधकैर्विराजमानवाक्पदै परब्रह्मव्यापकं भजे राममद्वयं भजे राममद्वयं भजे राममद्वयं शिवप्रदं सुखप्रदं भवच्छिदं भ्रमापहं विराजमानदेशिकं भजे राममद्वयं भजे राममद्वयं भजे राममद्वयम्। रामाष्टकं पठति यः सुखदं सुपुण्यं व्यासेन भाषितमिदं शृणुते मनुष्याः विद्यां श्रियं विपुलसौख्यमनन्तकीर्तिं सम्प्राप्य देह विलये लभते च मोक्षम्।